इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रधानमन्त्रिणा नवीन चन्द्र रामगुलामेन सह वार्तां करिष्यति। सहैव एकं सामुदायिक कार्यक्रमपि सम्बोधयिष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य भटिण्डा नगरे पञ्जाब राज्यस्य केन्द्रीय विश्वविद्यालयस्य दीक्षान्त समारोहं सम्बोधितवती। उक्तवती च यत् अयं विश्वविद्यालयः न केवलं भारतस्य अपितु विदेशस्यापि विविध संस्कृतीनां संगमस्थानमस्ति। केन्द्र प्रशासनेन आगामिषु वर्षत्रयेषु देशस्य प्रत्येकस्मिन् जनपदे दैनन्दिन परिचर्या कर्करोग सम्बद्ध केन्द्राणि उद्घाटयिष्यन्ते। मार्च इति द्विदलस्य शुल्कमुक्तायातः आगामी वर्षस्य मार्च मासस्य 31 दिनाङ्कपर्यन्तं यावत् प्रशासनेन विस्तारितः। अपि च क्रीडामन्त्रालयेन भारतस्य मल्लयुद्धसङ्घस्य निलम्बनम् अपसारितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य मॉरिशस देशस्य पूर्व राष्ट्रपतये सर अनिरुद्ध जगन्नाथाय, मॉरिशस देशस्य पूर्व प्रधानमन्त्रिणे सर सीवू सागर रामगुलामाय च पैम्प्लिमॉसस इत्यस्य सर सीवू सागर रामगुलाम बोटानिकल गार्डन इत्यत्र श्रद्धाञ्जलिं समर्पितवान्। सामाजिक सञ्चारपटले एकस्मिन् सन्देशे प्रधानमन्त्री मोदी मॉरिशस देशस्य प्रगत्यां द्वयोः नेत्रोः स्थायि रिक्थाय अथ च भारत मॉरिशस सम्बन्धाय तयोः सुदृढ भूमिकां स्मरणं कृतवान्। पुष्पाञ्जलि समारोहानन्तरं श्री मोदी तथा च मॉरिशस देशस्य प्रधानमन्त्री डॉ नवीन चन्द्र रामगुलामः ऐतिहासिकोद्याने एक पेड़ मां के नाम इत्येतस्य उपक्रमस्य भागरूपेण एकं वृक्षं रोपितवन्तौ। श्री मोदी आभारं प्रकटितवान् अथ च अस्मिन् उपक्रमे डॉ नवीन चन्द्र रामगुलामस्य सहभागितायाः प्रशंसां कुर्वन् उक्तवान् यत् असौ प्रकृति मातृत्व स्थिरताभ्यः च कार्यं करोति। प्रधानमन्त्री नरेन्द्र मोदी द्विदिवसीय यात्रायै अद्य प्रातःकाले मॉरिशस देशं सम्प्राप्तवान्। मॉरिशस देशस्य प्रधानमन्त्री नवीन चन्द्र रामगुलामः श्री मोदिनः विमानपत्तनस्थानके भव्यं स्वागतं कृतवान्। सामाजिक सञ्चारपटले एकस्मिन् सन्देशे श्री मोदी स्वीय स्वागतार्थं प्रधानमन्त्रिणः नवीन चन्द्र रामगुलामस्य उपस्थित्यै आभारं प्रकटितवान्। प्रधानमन्त्री मोदी राष्ट्रपतिना धरम गोखलेन सह मिलितवान् अथ तस्मै महाकुम्भस्य पवित्र जलमपि प्रदत्तवान्। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रधानमन्त्रिणा नवीन चन्द्र रामगुलामेन सह वार्तां करिष्यति। सहैव असौ एकं सामुदायिक कार्यक्रमपि सम्बोधयिष्यति। भारतीय समुदायस्य जनाः अपि प्रधानमन्त्रिणः स्वागतं कृतवन्तः। भारतीय नर्तकाः गायकाश्च सांस्कृतिक कार्यक्रमं प्रस्तुतवन्तः। राष्ट्रपतिः द्रौपदी मुर्मुः उक्तवती यत् पञ्जाब राज्यस्य केन्द्रीय विश्वविद्यालयः न केवलं भारतस्य अपितु विदेशस्यापि विविध संस्कृतीनां संगमस्थानमस्ति। भारतस्य विविधता अत्र छात्र शिक्षकयोर्मध्ये दृश्यते। एतादृशानि संस्थानानि अस्माकं देशस्य सजीवस्य समृद्धस्य च संस्कृतीनां प्रतिनिधि संस्थानानि सन्ति। सा अद्य भटिण्डा नगरे विश्वविद्यालयस्य 10मं दीक्षान्त समारोहं सम्बोधितवती। राष्ट्रपतिः आशां प्रकटितवती यत् विश्वविद्यालयः भारतस्य विविधतायाः, एकतायाः, उत्कृष्टतायाः च उत्कृष्टोदाहरणानि निरन्तरं प्रस्तुतं करिष्यति। यहाँ के अध्यापक समुदाय में भी भारत की विविधता झलकती है। ये अखिल भारतीय प्रतिनिधित्व
आपके संस्थान की सराहनीय विशेषता है। इस विश्वविद्यालय में छात्रों और छात्राओं की संख्या लगभग बराबर है। अन्य देशों के विद्यार्थियों भी यहाँ शिक्षा प्राप्त कर रहे हैं। ऐसे संस्थान हमारे देश की जीवंत और समृद्ध संस्कृति है। प्रतिनिधि संस्थान है। मैं आशा करती हूँ कि बठिंडा विश्वविद्यालय परिवार के सभी सदस्य भारत की विविधता, एकता और उत्कृष्टता के प्रभावशाली उदाहरण प्रस्तुत करते रहेंगे। तलवंडी साबो इत्यस्य समीपे स्थापितं तख्त श्री दमदमा साहिब इत्यत्र श्री गुरु गोविंद सिंहः स्वस्य सक्रिय संघर्षकाले किञ्चित् समयं व्यतीतवान्। तस्य उल्लेखं कृत्वा राष्ट्रपतिः अवदत् यत् विश्वस्य अत्यन्तं पवित्रस्य तीर्थस्थलस्य आध्यात्मिक शक्तिः अत्र विद्यते। सा अवदत् यत् अस्य स्थानस्य पवित्रं नामकरणं गुरु गोविंद सिंहेन गुरु की काशी इति कृतम्। तस्मात् भूमिरैषा शौर्यस्य आध्यात्मिक स्थिरतायाः च संगमः अस्ति। दीक्षान्त समारोहे 31,000 स्नातकाः, 60 PhD इति विद्यावारिधि उपाधयः अथ 43 स्वर्णपदकानि च उत्कृष्ट छात्रेभ्यः च प्रदत्तानि। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रप्रशासनेन आगामिषु वर्षत्रयेषु देशस्य प्रत्येकस्मिन् जनपदे दैनन्दिन परिचर्या कर्करोग सम्बद्ध केन्द्राणि उद्घाटयिष्यन्ते। अद्य राज्यसभायां पूरकप्रश्नस्य उत्तरं ददता केन्द्रीय स्वास्थ्य मन्त्री जेपी नड्डा अवदत् यत् 25,2026-2027 तमे वर्षे 200 दैनन्दिन परिचर्या कर्करोग केन्द्राणि उद्घाटितानि भविष्यन्ति। सद्यः एव प्रकाशितं प्रतिवेदनम् उद्धृत्य श्री नड्डा अवदत् यत् आयुष्मान भारत पीएम जन आरोग्य योजनायाः कार्यान्वयनेन कर्करोगिणां परीक्षणात् 30 दिवसेषु उपचारः आरभ्यते। सः अवदत् यत् राष्ट्रिय स्वास्थ्याभियानस्य अन्तर्गतं निम्नमूल्येषु गुणवत्तापूर्णं स्वास्थ्य सेवा प्रदानाय प्रशासनं कार्यं कुर्वन्नस्ति। नेशनल हेल्थ मिशन के तहत हेल्थ को हम अफोर्डेबल, एक्सेसिबल और उसके साथ साथ इक्विटेबल बनाने के लिए हम क्वालिटी हेल्थ केयर देने का प्रयास एनएचएम के माध्यम से कर रहे हैं और उसमें हम बहुत तरीके की सपोर्ट कर रहे हैं। टेक्निकल सपोर्ट भी कर रहे हैं, मैन पावर सपोर्ट भी कर रहे हैं, फाइनेंशियल सपोर्ट भी कर रहे हैं। मार्च इति द्विदलस्य शुल्कमुक्तायातः आगामी वर्षस्य मार्च मासस्य 31 दिनांकपर्यन्तं यावत् प्रशासनेन विस्तारितः। विदेश व्यापार महानिदेशालयेन एकस्याम् अधिसूचनायाम् उक्तं यत् मार्च द्विदलस्य मुक्तायात नीतिः 26-2000 वर्षस्य मार्च मासस्य 31 दिनांकपर्यन्तं विस्तारिता अस्ति। अस्मिन् वर्षे मार्च मासस्य अन्त्यपर्यन्तं पूर्वमेव इदं प्रावधानमासीत्। एषः पदक्षेपः आन्तरिक विपणिषु मूल्यानि स्थिरीकर्तुं साहाय्यं करिष्यति। म्यांमार देशः भारते माषस्य मुख्य निर्यात देशः अस्ति। भारतं म्यांमार देशेन सहैव सिंगापुर, थाईलैंड, ब्राजील देशेभ्यः अपि माषस्य आयातं करोति। राज्यसभायां शिक्षा मन्त्रालयस्य कार्याचरणे चर्चा समारब्धा। चर्चायाः आरम्भं कुर्वन् कांग्रेस दलस्य दिग्विजय सिंहः शिक्षकानां कौशलस्य प्रशिक्षणस्य च विषये चर्चां कृतवान्। सः अवदत् यत् विश्वविद्यालयेषु शोधच्छात्राणां कृते JRF इति कनिष्ठ शोधछात्रवृत्ति प्रदातुं विलम्बः भवति। श्री सिंहेन आरोपितं यत् केन्द्रप्रशासनं निज विश्वविद्यालयेभ्यः GST इति वस्तु सेवाकरं गृह्णाति यत् पूर्वं कदापि नासीत्। केन्द्रीय गृहमन्त्री अमित शाहः उक्तवान् यत् पूर्वोत्तरस्य छात्राणां वृत्त्यावसराय स्वक्षेत्रं त्यक्तुम् आवश्यकता न भविष्यति। तत्रैव तेषां वृत्त्यावसरः प्राप्यन्ते। पाकिस्ताने अद्य बलोचिस्तानस्य माच क्षेत्रे शस्त्रधारिणः आतंकवादिनः आक्रमणं कृत्वा पेशावर क्वेटा जफर एक्सप्रेस इत्यस्य 450
प्यधिकाः यात्रिणः निगृहीताः अभवन्। वार्ता संचार माध्यमेषु बलूचिस्तानस्य प्रशासनस्य प्रवक्त्रा शाहिद रिंद इत्यनेन उक्तं यत् बलूचिस्तान प्रान्तस्य क्वेटा नगरात् खैबर पख्तूनख्वा नगरस्य पेशावर नगरं प्रति गम्यमाने रेलयाने आक्रमणावधौ प्रचण्डाग्निकाण्डं जातम् इति वार्ताः।